अथ श्री नवग्रह स्तोत्रम्। जपाकुसुम संकाशम काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधी शंख तुषाराभं क्षीरोदार्णव संभवं नमामि शशिनं सोमं शंभोर्मुकुटे भूषणम्। धरणी गर्भ संभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। प्रियं गुकलीकाशामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। ऋषीणां च गुरु कांचन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रयमाग्रजं छायामार्तण्डसम्भुतं तन्नमामि सनेश्चरम्। विमर्दनं सिंहिका गर्भसंभूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकोरम् तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुस्माहितः दिवावाय दिवारात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणाश्च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यम् अतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ता सर्वाः प्रशमयन्ति व्यासो घृतेन संशयः। इति श्रीव्यासविरचितं श्रीनवग्रहस्तोत्रं सम्पूर्णम्।